नमस्ते। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं चैव ततो जयमुदीरयेत्। व्यासविरचितं महाभारतम् अतिविस्तृतं। तस्मिन् 18 पर्वाणि, उपशतानि उपपर्वाणि, उपचतुस्सप्तत्यधिकपञ्चशताधिकद्विसहस्र अध्यायाः, लक्षाधिकाः श्लोकाः च वर्तन्ते। तस्मिन् उपपञ्चत्रिंशत् उपाख्यानानि अपि सन्ति। रामोपाख्यानं, हरिश्चन्द्रोपाख्यानं, व्याधगीतोपाख्यानं, नहुषोपाख्यानम् इत्यादीनि कानिचन उदाहरणानि। अद्य शकुन्तलोपाख्यानं पश्यामः। महाभारतस्य आदिपर्वणि विद्यमाने सम्भव उपपर्वणि वंशविषये पृष्टे सति वैशम्पायनः जनमेजयं शकुन्तलोपाख्यानम् उवाच। अस्य कथावस्तु एवमस्ति। चन्द्रवंशीयः पौरवराजा दुष्यन्तः आकेटार्थं वनं गच्छति। तत्र कण्वऋषेः सुरम्यम् आश्रमपदं दृष्ट्वा तम् उपासितुम् आश्रमं प्रविशति। आश्रमे विश्वामित्रमेनकयोः पुत्री श्रीरिवरूपिणी शकुन्तला दुष्यन्तस्य अतिथिसत्कारं कृत्वा पुष्पचयनार्थं गतः कण्वऋषिः मुहूर्ते पुनरागच्छति इति सूचयति। दृष्टमात्रेण मोहान्वितः राजा राजपुत्री त्वं भार्या मे भव इति वदति। स्वपुत्रः युवराजः भवेत् इति समयं कृत्वा सा अङ्गीकरोति। कञ्चित् कालं तया सह उषित्वा त्वां नाययिष्यामि इति उक्त्वा नगरं प्रति निर्गच्छति राजा। किन्तु ताम् आनेतुं कमपि न प्रेषयति। गच्छता कालेन आश्रमे पुत्रं जनयति शकुन्तला। 6 वर्षानन्तरं यौवराज्याभिषेकसमयः आगतः इति कण्वऋषिः तां पुत्रेण सह दुष्यन्तं प्रति प्रेषयति। किन्तु दुष्यन्तः तु न स्मरामि त्वाम् इति तां निराकरोति। चकिता शकुन्तला तं गर्हति। तदा अशरीरवाणी शकुन्तलायाः सत्यवचनं निरूपयति। स्वयमेव अङ्गीकरोमि चेत् लोकस्य शङ्का भवेत् इति शकुन्तलां सान्त्वयित्वा तां पट्टमहिषीं करोति दुष्यन्तः। उभयोः पुत्रः एव भरतः इति विख्यातः जातः। तेन पालितः देशः भारतदेशः। अस्याः कथायाः आधारेण कविकुलगुरुणा कालिदासेन विरचितम् अभिज्ञानशाकुन्तलम् इति शृङ्गाररसनिस्यन्दमानं नाटकं तु विश्वविख्यातम्। काव्येषु नाटकं रम्यं, तत्र रम्या शाकुन्तला, तत्रापि च चतुर्थो अङ्कः, तत्र श्लोकचतुष्टयम् इति उक्तिः प्रसिद्धा एव। स्वस्य अद्भुतकल्पनाशक्त्या लोकोत्तरकथापात्रचित्रणेन अप्रमेयकथागुम्फनेन च महाभारते विद्यमानं खलनायकं दुष्यन्तमपि दयार्हम् आदर्शम् उदात्तनायकम् अकरोत् कालिदासः। एतत् कथं साध्यम्? महाभारतनाटकयोः कथाभेदान् पश्यामः चेत् अवगच्छामः। महाभारते
आकेटे दुष्यन्तः सहस्राधिकमृगाणां हननं करोति, किन्तु नाटके एकस्य हरिणस्य अनुकरणं करोति। मृगः न हन्तव्यः इति तापसानां प्रार्थनया बाणं प्रतिसंहरति। दुष्यन्तः धार्मिकः, सुशीलः च इति अत्र सुस्थितः। नाटके कानिचन पात्राणि कविकल्पितानि। अनसूया प्रियंवदा च शकुन्तलायाः सख्यौ। तयोः माध्यमेन शकुन्तलायाः मुग्धस्वभावः सुप्रतिष्ठितः। एवमेव विदूषकद्वारा दुष्यन्तस्य प्रेमस्वभावः, विरहवेदना च सम्यक् वर्णिता। महाभारते कण्वऋषिः फलानि आहर्तुं गतः। नाटके तु शकुन्तलायाः दैवस्य प्रतिकूलं शमयितुं सोमतीर्थं गतः। शकुन्तला विधिवशात् दुःखम् अनुभविष्यति इति अत्र पूर्वसूचना। महाभारते गान्धर्वविवाहपूर्वं स्वपुत्रः युवराजा भवेत् इति समयं करोति शकुन्तला। नाटके तु सरला सा राजवचनम् अनुकरोति। महाभारते पुत्रजननात् परमेव राजसभागमनं। नाटके आपन्नसत्त्वा शकुन्तला राज्ञः तिरस्कारेण मूर्छिता भूत्वा सहृदयान् दीनसागरे प्लावयति। कालिदासः तु नाटके एवं कथासूत्रं वयति। यदा दुर्वासमुनिः कण्वाश्रमम् आगच्छति तदा शकुन्तला दुष्यन्तस्मरणेन निरता भवति। कुपितः मुनिः सः त्वां विस्मरति इति शपति। राज्ञः विस्मरणं तु दुर्वासमुनेः शापवशात् एव इति प्रतिपादयित्वा दुष्यन्तं प्रति करुणाम् उत्पादयति कालिदासः। दुष्यन्तेन पूर्वं दत्तम् अङ्गुलीयकं शकुन्तलायाः हस्तात् च्युत्वा नद्यां पतति। मीनस्य अन्ते अङ्गुलीयकं प्राप्य यदा धीवरः दुष्यन्तम् अङ्गुलीयकं दर्शयति तदा दुष्यन्तः सर्वं स्मृत्वा विरहतापेन सन्तपति। नाटकस्य षष्ठाङ्के राज्ञः पश्चात्तापः सानुमती नाम अप्सरकन्यावचनैः विस्तृतेन निरूपितः। एतत् सर्वं महाभारते नास्ति। कथायाः प्रवाहनिमित्तं नाटके देवासुराणां युद्धे इन्द्रस्य साहाय्यं कृत्वा पुनरागमनमार्गे मारीचाश्रमम् आनयति इन्द्रस्य सारथिः मातलिः। तत्रैव पुत्रेण सह शकुन्तलामपि प्राप्नोति दुष्यन्तः। इन्द्रस्य अपि साहाय्यं कर्तुं दुष्यन्तस्य सामर्थ्यम् अस्ति। सः महान् वीरः इति अत्र उक्तः। महाभारते दुष्यन्तः शकुन्तलायाः केवलं सान्त्वनं करोति। नाटके तु शकुन्तलायाः पादयोः प्रणिपत्य क्षमाप्रार्थनां करोति। अनेन सर्वेषां प्रीतिपात्रं भवति दुष्यन्तः। कथायाः समापनार्थं कण्वऋषिं मेनकां च शकुन्तला दुष्यन्तयोः मेलनवार्तां प्रापयति मारीचमुनिः। तस्य आशीर्वचनैः नाटकस्य सुखसमाप्तिः भवति। सत्यं वद, धर्मं चर, क्षमस्व, श्रद्धां पालय, प्रेमं पावनं कुरु, दैवे विश्वासं धारय इति
अस्मान् बोधयति शकुन्तलोपाख्यानं। जयतु संस्कृतं, जयतु मनुकुलं। धन्यवादाः।